नमो रुद्रेभ्यो रुद्रेभ्यो नमो नमो रुद्रेभ्यो ये रुद्रेभ्यो नमो नमो रुद्रेभ्यो ये रुद्रेभ्यो ये रुद्रेभ्यो रुद्रेभ्यो ये पृथिव्यां ये रुद्रेभ्यो रुद्रेभ्यो ये पृथिव्यां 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 ये अंतरिक्षे ये पृथिव्यां ये अंतरिक्षे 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 ये दिवि अंतरिक्षे ये दिवि ये दिवि ये शां दिवि ये शां दिवि ये शामन्नमन्नं ये शां दिवि ये शामन्नं ये शामन्नमन्नं ये शामन्नं वातो वातोन्नं ये शामन्नं वातः अन्नं वातो वातोन्नमन्नं वातो वर्षं वातोन्नमन्नं वातो वर्षं वातो वर्षं वातो वर्षमिष वैषवो वातो वर्षमिषवः वर्षमिष वैषवो वर्षमिषवस्तेभ्यस्तेभ्यैषवो वर्षमिषवस्तेभ्यः इषवस्तेभ्यस्तेभ्यैषवैषवस्तेभ्यो दशतेभ्यैषवैषवस्तेभ्यो दश तेभ्यो दशतेभ्यस्तेभ्यो दश प्राचीर्दशतेभ्यस्तेभ्यो दश प्राचीः दश प्राचीर्दश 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 दक्षिणा दश प्राचीर्दश दक्षिणा दश दक्षिणा दश दक्षिणा दश दक्षिणा दश दक्षिणा दश दक्षिणा दश प्रतीचीर्दश दक्षिणा दश प्रतीचीः दश प्रतीचीर्दश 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 प्रतीचीर्दशोदीचीर्दश प्रतीचीर्दशोदीचीः दशोदीचीरुदीचीर्दश दशोदीचीर्दश उदीचीर्दश दशोदीचीरुदीचीर्दशोर्ध्वा दशोदीचीरुदीचीर्दशोर्ध्वा दशोर्ध्वा ऊर्ध्वा दशोर्ध्वास्तेभ्य ऊर्ध्वा दशोर्ध्वास्तेभ्यः ऊर्ध्वास्तेभ्यस्तेभ्य ऊर्ध्वास्तेभ्यो नमो नमस्तेभ्य ऊर्ध्वास्तेभ्यो नमः तेभ्यो नमो नमस्तेभ्यस्तेभ्यो नमस्ते ते नमस्तेभ्यो नमस्ते नमस्ते ते नमो नमस्ते नो नस्ते नमो नमस्ते नः तेनो नस्ते तेनो मृडयन्तु नस्ते तेनो मृडयन्तु ते तेनो मृडयन्तु नो मृडयन्तु नो मृडयन्तु ते मृडयन्तु नो मृडयन्तु ते मृडयन्तु ते मृडयन्तु ते नो नस्ते मृडयन्तु ते यं यं विष्मो यं ते यं विष्मा यन् विष्मो यं विष्मो यो विष्मो यन् विष्मो यः विष्मो यो विष्मो यश्च च यो विष्मो यश्च च यो यश्च नो नश्च यो यश्च नो नश्च च नो द्वेष्टि नश्च च नो द्वेष्टि
नोद्वेष्टि द्वेष्टि नो नोद्वेष्टितं तं द्वे नोद्वेष्टितं द्वेष्टितं तं द्वेष्टि द्वेष्टितं वो वस्तं द्वेष्टि द्वेष्टितं वः तं वो वस्तं तं भोजं भेजम्भे वस्तं तं भोजम्भे भोजम्भे जम्भे वो भोजम्भे जम्भे वो भोजम्भे दधामि जम्भे दधामि दधामि जम्भे जम्भे दधामि दधामीति दधामि सक्षेदं पश्य विधर्तरिदं पश्य नागेदं पश्य रमतिः परिष्ठा ऋतं वरिष्ठम् अमृतायान्याहुः सूर्यो वरिष्ठो अक्षभिर्विभाति अनुद्यावा पृथिवी देवपुत्रे दीक्षासि तपसो योनिः तपोसि ब्रह्मणो योनिः ब्रह्मासि क्षत्रस्य योनिः क्षत्रमस्य ऋतस्य योनिः ऋतमसि भूरारभे श्रद्धां मनसा दीक्षां तपसा विश्वस्य भुवनस्याधिपत्यै सर्वे कामा यजमानस्य सन्तु।